राम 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 गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो गुरुरेव गतिः गुरुमेव भजे गुरुनैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो गुरुरेव गतिः गुरुमेव भजे गुरुनैव अस्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जन्हु कन्या प्रवाहवते राम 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 वेलकम टू ऑल ऑफ यू फॉर टूडेज क्लास ऑफ लर्न टू चैंट विष्णु सहस्त्र आई गेस इन द लास्ट क्लास वी हैड लर्न 50 श्लोकास uh,

शशिवर्णं प्रसन्नवदनं प्रसन्नवदनन्ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् व्यासं वसिष्ठनप्तारम् शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुकतातन्तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अथ ध्यानम् क्षीरोदन्वत् देशे शुचिमणिविलसत्सैकते मौक्तिकानाम् माला क्लुप्तासनस्थः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दिनः पुनीयादरि भूपादौ यस्य नाभिर्वियद च नेत्रे कर्णावाशा शिरोद्यौर्मुखमपि दहनो यस्य वा स्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो गन्धर्वदैत्यैः चित्रं रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासम् श्रीवत्सांगोदभासीतांगं पुण्योपेत पुंडरीकायताक्ष विष्णु वंदे सर्वोकनाथ नम समस्त भूताय भूभृते भूता अनेक रूप रूपाय रूपा विष्णवे प्रभ विष्णवे सशंख चक्रम सकिरीट कुंडलम नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणीसत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ विश्वस्मै नमः विहान् पञ्चविंशतिपर्यन्तम् विश्व विष्णुष्कार भूतभव्य भवत् भूतकूतृद्भाव भूता प्रधान पुरुषेश्वर नार सिंह वपुश्रीमान केशव पुरुषोत्तम सर्व सर्व शिव स्थाणु भूतादिर्निधिरव्यय संभव भावनो भर्ता पुष्कराक्षो अक्षो महास्वना हा अनादिनि धनोधाता विधाता धातुरुत्तमा ऋषि के शहा पदमा हो मेर प्रभु हो विश्वकर्मा मनुष्यस्ता स्थाविष्ठस्थाविरोध्रुवा हा अक्राह्यशाश्वत कृष्णा लोहिता भूतस्त्रकुब्धा <coughs> पवित्र मंगल प्राणद ईशानाणाण ज्येष्ठ श्रेष्ठ प्रजापति हिण्यगर्भो भूगर्भ मधव मधुसूदन ईश्वर विक्रमीधन मेधावी विक्रम क्रम अमो दुराधर्ष कृत सुरेश सुश्शरण शर्मा ईश्वरेता प्रजा अहस् संवत्सरोव्याल प्रत्यय सर्वदर्शन अजस्वर सिद्ध सिद्धि वृषा वृशाक सर्वयोग विनिश्रितः सत्यः समात्मा सम्मितः समः वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुः विश्वयो निशुचिश्रवाः अमृतः शाश्वतस्थाणुः वरारोहो महातपाः विश्वक्षेनो विश्वनातन वेदो वेद वेदा विद्यंगेदेदी कवि लोकाध्यक्ष धर्माध्यक्षता चुरात्मा चतुर्व्यूह चुर्दुज भ्रजिष्णुर्भोजन भोक्ता सहिष्णुजगदाजिज अनघो विजयोजेता विश्वयो नुनर्वसु उपेन्द्रो वन प्रांशु अमोघ शुचिर्जि अतीन्द्र संग्रह सर्ग वेद्यो वैद्य योगी वीरा माधव मधु अतीन्द्रिय महामत्साह महाबल महाबुद्दिर्महीय महाशक्तिर्म्युतिर्देश महा महा वु श्रीम अमेयत्मा महाद्रधृत महेश्वासो मही भर्ता श्रीनिवास सतांगति गति गोविंदो गोविद मरीचिर्दमनो हंस सुपर्णुगोत्तम सुतपा पद्मनाभ प्रजापति अमृत्युसृक्सी सिंह सन्धता सन्धिमन स्थिरा अजोर्मर्षण शास्तात्मा सुरारीह गुर्गुतमो धाम सत्य हा निषो निमीश सृग्वी वाचस्पतिदारधी अग्रणीर्ग्रामी न्यायो नेता समी सहस्रमूर्धा विश्वात्मा सहस्राक्ष आवर्तनतात्मा संहृत संप्रमर्दन आह संवर्तको वह अनिधरणिधर विद्या अस्तिवा सुप्रसाद प्रसन्न आत्मा सुप्रसाद प्रसन्नात्मा आत्मा विश्व जग विश्व भुविभु सत्कर्त्ता सकृतस साधु नारायणो नरह असंखेयो प्रमेयात्मा विशिष्ट शिष्ट सिद्धार्थ सिद्ध संकल्पा सिद्धि दस सिद्धि साधना हा ही वृश्य विष्णु हो वृश्य वर्धनो वर्ध मानस्य विविक्तस्तुतिसागरा सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नईकूपो बृहद्रूप शिपिविष्ट प्रकाशन ओजस्तेजोद्युतिधर प्रकाशात्प्टाक्ष मंत्र चंद्रा शुर्भास्करुति अमृतांशूद्भव भानु शशबिंदुसु औषधंजगत सेतु सत्य सत्यधर्मपराक्रमः पराक्रम भूत भव्य भवन्नाथ पवन पावनो नल काम काम कृत्कांता काम काम युगादिकृत युगावर्ता नैकमायो महाशनः अदृश्यो व्यक्तूप सहस्रजितनजित इष्टो विशिष्ट शिष्टे शिखंडीनहुषो वृषा क्रोधहा क्रोधकृत्कर्ता विश्वर्मी झर अच्युत प्रथिप्राण प्राणदो प्रान अपाम् निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरोधुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरश्शौरिजनेश्वरः अनुकूल पद्मी पद्मनिभेक्षण पद्मनाभोर विन्दाक्ष पद्म गर्भ शरीर भृत महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलश्चरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवान्समितिञ्जयः विक्षरोरोहितो मार्गः हेतुर्दामोदरः सह महीधरो महाभागः वेगवानमिताशनः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणम् कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदोद्ध्रुवः परर्धिः परमस्पष्टः तुष्टव पुष्टशुभेक्षना हा रामो विरामो विरतो मार्गो ने यो नयो नया हा वीरशक्तिमताम श्रेष्ठा हा धर्मो धर्माविदुत्तमा हा वैकुण्ठपुरुषाप्राना हा प्रानादप्रानावप्रथु हु हिण्यगर्भ शु्न व्यायुरक्षज ऋतुसुदर्शन काल परीपरीग्रह उग्र संवत्सरो दक्ष विश्रा विश्वक्षिण विस्तावरस्थु प्रमाण बीजम व्यय अर्थ महाकोश महाभोगो महाजन अनिणस्थविष्ठो भू धर्मयूपो महामखः नक्षत्रने नक्षत्री क्षम क्षा यज्ञयिज्यो महेज्यश्च क्रतुः सत्रम् गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधः वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भोधनेश्वरः धर्मगुब्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः मिस्सत्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृद्गुरुः उत्तरो गो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुजित्पुरुसत्तमः विनयोजयः सत्यसन्धः दाशार्हःसात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः We had learned till here. Um, the reason why we also chant entire um, syllabus rather than whatever we learned in the previous class is so that it also becomes practice for all of you. So I am assuming that all of you are chanting along with as when we are chanting, being unmute. I mean, you can you are mute by with mute only you are chanting you're, and you are practicing. That's what the assumption is. Please do it. Uh, continue. Please continue doing it. Maybe you should also start. You should also continue to do with louder, so that each letter you will be able to practice while we are chanting. With that, we'll go to the next sloka. Vihan. Ajo mahar Ajo mahar

महारहस्वाभाव्य सिकम्स डबल धे अजो महारहस्वाभाव्य जिता मित्र प्रमोदन जिता मित्र विसर्ग इज फॉलोड बै पका प जिता मित्र प्रमोदन आनंदो नंदनो नंद सत्यधर्मा त्रिविक्रम धर्मा इज माइज इज दीर्घ सत्यधर्मा ्रम धज महाप्राण अजो महार्भा्य जिता मित्रोदन अजो महारिता मित्रोदन अजो महार्भा्य जिता मित्र

अजो महार्हस्वाभाव्यः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः अजो महार्हस्वाभाव्यः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्द

Okay. Somebody is trying to disturb here saying fake stop. I'm not sure who is this. I'm not sure who is this. Uh, somebody by name. I guess it says the God. Fake, fake, ridiculous. I'm not sure. I'm sorry, um, there are too many questions, too many comments there. That's why I stopped. Just give me two minutes till the time I let me sort this. ंदनो ah, नंद्रमान <laughs> अजो महारा जिता मित्र प्रमोदन आनंदो नंदनों नंद सत्य धर्मिक्रम विद्या महर्षि कपिलाचार्य महर्षि कपिलाचार्यः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः कृतज्ञो मेदिनीपतिः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः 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 महाशृङ्गः कृतान्तकृते महाशृङ्गः कृतान्तकृत महाशृङ्गः कृतान्तकृत महर्षिः कपिलाचार्यः महर्षिः कपिलाचार्यः विसर्ग इजोड महर्षि कपिलचार्यतज मेदिनीपतिपदस्त्रद्यक्ष महाप्रणद्धिपदिदशाध्यक्ष महाश्रृंग महाशृंग अगेन सिं विसर्ग फॉलोड बैक श्रृंग I guess it is coming in next few lokas also where विसर्गाः followed by ककारा महाशंक्क कृतांत कृते that अधिष्ठल का कम्प महाशंक्क कृतांत कृते महर्षि कपिलाचार्यः तत्त्यो मेदिनी पति ही महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः दिनीपतिः महाशृङ्गः कृतान्तकृते त्रिपदस्त्रिदशाध्यक्षः महाश्रृङ्गः

कपिलाचार्य कृतज्ञो मेदिनीपति हि त्रिपदस्त्रिदशाध्यक्षः महाशिंग कृतान्तकृतः कृतग्न्यो मेदिनीपति हि त्रिपदस्त्रिदशाध्यक्षः कृतान्तकृत महावराहो गोविन्दः महावराहो गोविन्दः महावराहो गोविन्दः सुषेण कनकाङ्गदी सुषेणः कनकाङ्गदी सुषेणः कनकांगदी गुह्यो गभीरो गहनः गुह्यो गभीरो गहनः गुह्यो गभीरो गहनः गुप्तश्चक्र गदाधरः गुप्तश्चक्र गदाधरः Um, I request all to wait Um, ram, ram, ram request for due to some issues, I have to end the class. I my suggestion is that I will end the class and start it again. Maybe after two minutes, I request all of you to join again, right? Please log off and log in again. I will end the class. Please join it after two minutes or so. Dhanyavadaha. We will rejoin in two minutes. Ram, Ram, Ram. Thanks for all of you for rejoining. I will give maybe two more minutes for um, others to join and then we will continue our class. I'm sorry for the inconvenience. Um, there was some disturbance externally for, for the class. Uh, that's why um, we had to disconnect and uh, start the class again. Some people won't have seen the uh, new invite that would have come. We'll wait for two more minutes and then we'll continue. Bhoneshwari Bhagini, I guess you've raised hand. Is there anything that you wanted to say? Bhoneshwari B, is there anything that you wanted to tell? Ah, vidya. Vidya ba, Biharama? Bhawan ba? Sera. Ah. Mahavara ho govindaha Mahavara ho govindaha Mahavara ho govindaha Sushena kanakangadi Sushena कनकांगदी सुषेण कनकांगदी गुह्यो गभीरो गहन गुह्यो गभीरो गहन गुह्यो गभीरो गुप्त चक्र गुप्त

गहनः गुप्तश्चक्रगदाधरः धा इस् गुप्तश्चक्रगदाधरः महावराहो गोविन्दः सुषेणः महावराहो गोविन्दः सुषेणः कनक

महराहो गोविंद सुषेण कनकांगदी गुह्यो गहन गुप्त है गुप्तश्चक्रगदाधरः महावरगोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनः गुप्तश्चक्रगदाधरः mm -hmm. वेधा स्वाङ्गोजितः कृष्णः वेधास्वाङ्गोजितः कृष्णः वेधा स्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः दृढस्सङ्कर्षणोच्युतः दृढस्सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः वरुणो वारुणो वृक्षः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः पुष्कराक्षो महामनाः पुष्कराक्षो महामनाः वेधाः and this एण्ड् इस् दीर्घ वेधाः स्वाङ्गोजितः कृष्णः स्वाङ्गोजितः कृष्णः दृढः धामः प्रणदृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः कृष्णः सङ्कर्षणोच्युतः स्वाङ्गो कृष्णः दृढस्सङ्कर्षणोच्युतः वेधा स्वाङ्गो जितः कृष्णः दृढस्सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वेधास्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वेधा स्वाङ्गो जितः कृष्णः दृढस्सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वेधा स्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगानी भगवान् भगानी भगवान्ली हलायुध वनमाली हलायुध वनमाली वनमाली हलायुध आदि

भगवान् प्राण महाप्राण भगहानन्दी अगेन् महाप्राण नन्दी इस् दीर्घ भगवान् भगहा नन्दी वनमाली हलायुधः धा महाप्राण अगेन् आदित्यो ज्योतिरादित्यः सहिष्णुः गतिसत्तमः सहिष्णुर्गतिसत्तमः भगवान् भग नन्दि वनमालि हलायुध भगवान् भग नी वनमालि हलायुध भगवान् भग नन्दि वनमालि हलायुध आदित्य ्योतिरादित्यः सहिष्णुर्गतिसत्तमः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः आदित्योद्यो वनमाली वनमालीहलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः टुडे अजो महार्हस्वाभाव्यः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातृविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृते महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनः गुप्तश्चक्रगदाधरः वेधास्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः Um, because of time I guess what we'll do is we will not do the practice we will have the practice in our next class With that we'll end today's class just a uh, quick announcement um, um, Monday um, next class is on Monday on Deepavali even though it is Deepavali the class will be there I would suggest everyone to join Sarve Bhavamto Sukhina hai, Sarve Samto Niramaya Sarve Bhadrani to. कचिदुखभावे काले वर्षत पर्जन्य पृथिवी स्यशानी देशो क्षोभरहिता ब्राह्मण सन्त निर्भया स्वस्ति प्रजाभ्य पिपालय मगेण गोब्राह्मणे शुभमस्त नि सुखिनो लोकास्मस्ता सुखिनो लोका समस्ता सुखिनो धन्यवाद राम राम, राम।